ओम मुनित्रयं नमस्कृत्य दुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र कारकप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे अष्टात्रिंशः पाठः गतपाठः प्रवृत्तः। अस्मिन् पाठे सर्वादौ अस्माभिः तत्र षष्ठी चानादरे इति सूत्रं पठितम्। अस्य सूत्रस्य अर्थः दृष्टः यत् अनादरे षष्ठी विभक्तिः भवति इति। अनादराधिक्ये भावलक्षणे षष्ठी सप्तम्यौ स्तः इति अर्थः पठितः। ततः अस्य सूत्रस्य उदाहरणं दृष्टं। रुदति रुदतो वा प्राव्राजीत् इति। नाम तत्र रुदति इति सप्तमी अपि भवति, रुदतः इति षष्ठी अपि भवति। तत्र अर्थः दृष्टः। रुदन्तं पुत्रादिकम् अनादृत्य संन्यस्तवान् इत्यर्थः इति अर्थो भवति इति। ततः स्वामीश्वराधिपतिदायादसाक्षिप्रतिभूप्रसूतैश्च इति अग्रिमं सूत्रं पठितम्। अस्य सूत्रस्य अर्थः दृष्टः यत् एतैः स्वाम्यादिभिः सप्तभिः योगे षष्ठी सप्तम्यौ स्तः इति। षष्ठ्यामेव प्राप्तायां पाक्षिकसप्तम्यर्थं वचनम् इत्युक्तं। गवाङ्गोषु वा स्वामी, गवाङ्गोषु वा प्रसूतः। अस्य उदाहरणस्य अर्थः दृष्टः। गवाङ्गोषु वा प्रसूतः इत्येतस्य गा एव अनुभवितुं जातः इति अर्थः दृष्टः। तत्र अन्यानि अपि उदाहरणानि, यथा गवाङ्गोषु वा ईश्वरः, गवाङ्गोषु वा अधिपतिः, गवाङ्गोषु वा दायादः इति अन्यानि अपि उदाहरणानि तत्र अस्माभिः दृष्टानि। ततः तत्र अग्रे तत्र विशिष्य दायाद इत्येतस्य शब्दस्य अर्थोऽपि दृष्टः। ततश्च अग्रिमं सूत्रं पठितम्। आयुक्तकुशलाभ्यां चासेवायाम् इति। आभ्यां योगे षष्ठी सप्तम्यौ स्तः तात्पर्ये अर्थे इति सूत्रस्यास्य अर्थः दृष्टः। तत्र आयुक्तशब्दस्य अर्थः दृष्टः व्यापारितः। आयुक्तः कुशलः वा हरिपूजने हरिपूजनस्य वा इति उदाहरणानि दृष्टानि। प्रत्युदाहरणं तु दृष्टम्। अयुक्तो गौः शकटे, क्षन्तव्यः, आयुक्तो गौः शकटे इति। अत्र आसेवार्थः नास्ति। ईषद्युक्तः इति अर्थः, नाम किञ्चिदेव युक्तः वर्तते, तथा एषः निपुणः नास्ति, कुशलः नास्ति, आयुक्तः नास्ति, कुशलः अथवा निपुणः नास्ति, किञ्चिदिव अस्य अभ्यासः जातः वर्तते इति अर्थः तत्र भवति इति अस्माभिः पठितम्। ततः अग्रे सूत्रं पठितं। यतश्च निर्धारणम्। गतसूत्रस्य उदाहरणं तु दृष्टम्। आयुक्तः कुशलः वा हरिपूजने हरिपूजनस्य। अस्तु अस्तु। ततः यतश्च निर्धारणमिति सूत्रं पठितं। जातिगुणक्रियासंज्ञाभिः समुदायात् एकदेशस्य पृथक्करणं निर्धारणं यतः, नाम यस्मात्, समुदायविशेषात्। ततः षष्ठीसप्तम्यौ स्तः इति अर्थः दृष्टः। नृणां नृषु वा ब्राह्मणः श्रेष्ठः, गवाङ्गोषु वा कृष्णा बहुक्षीरा, गच्छतां गच्छत्सु वा धावन् शीघ्रः, छात्राणां छात्रेषु वा मैत्रः पटुः इति जातिगुणक्रियासंज्ञाभिः चत्वारः विषयाः तत्र खलु पठिताः। पृथक् पृथक् उदाहरणम् अस्माभिः अत्र दृष्टम्। सम्यक्। ततः
अग्रिमं सूत्रम् अस्माभिः पठितं पञ्चमी विभक्ते इति। तत्रोक्तं विभागो विभक्तं निर्धार्यमाणस्य यत्र भेदः एव तत्र पञ्चमी स्यात् इति अर्थः दृष्टः। माथुराः पाटलिपुत्रकेभ्यः आढ्यतराः इति उदाहरणम् इदम् अत्र दृष्टं। ततः अग्रिमं सूत्रमस्माभिः पठितं साधुनिपुणाभ्यामर्चायां सप्तम्यप्रतेः इति। तस्य अर्थः दृष्टः। आभ्यां योगे सप्तमी स्यात् अर्चायाम् इति, न तु प्रतेः योगे इति पठितं। मातरि साधुर्निपुणो वा इति उदाहरणं तत्र दृष्टम्। अर्चायां किं निपुणो राज्ञो भृत्यः इति। नाम अत्र तु तत्त्वकथनं भवति, तत्त्वकथने तात्पर्यम् अस्ति इत्युक्तं। ततः वार्तिककृता उक्तम् अप्रत्यादिभिरिति वक्तव्यम्। अप्रतेः इति प्रतिषेधः नैव पर्याप्तः। प्रत्यादयः केचन शब्दाः वर्तन्ते, तेषां योगे न इति। किन्न साधुनिपुणाभ्याम् अर्चायां गम्यमानायां तत्र सप्तमी विभक्तिः न इति भावः। अतः तत्र उक्तं साधुनिपुणो वा मातरं प्रतिपरि अनुवा इति प्रत्युदाहृतमित्यर्थः। ततः प्रसितोत्सुकाभ्यां तृतीया च इति सूत्रम् अस्माभिः पठितं। सूत्रस्यास्य अर्थः दृष्टः यत् आभ्यां योगे तृतीया स्यात् चात् पञ्चमी इति। प्रसितः उत्सुकः वा हरिणा हरौ वा इति अत्र उदाहरणं दृष्टं। तदनन्तरं प्रसितशब्दस्य उत्सुकशब्दस्य च कथं तत्र केषु नाम के अर्थाः भवन्ति इति अर्थस्फोरणाय कोशप्रामाण्यमपि अस्माभिः व्याख्यायां दृष्टं। ततः नक्षत्रे च लुपि इति सूत्रस्य केवलः आरम्भः एव अस्माभिः कृतः। नक्षत्र इत्यनन्तरं प्रकृत्यर्थे सतीति शेषः इत्युक्तम्। अतः प्रकृते तत्र सूत्रस्य पदच्छेदः अत्र च किं किम् अनुवर्तते इति च तावदेव अस्माभिः विचारितं। प्रसितोत्सुकाभ्यां तृतीया इत्यतः तृतीया, साधुनिपुणाभ्याम् अर्चायां सप्तम्या प्रतः इत्यतः सप्तमी, सप्तम्यधिकरणे च इत्यतः मण्डूकवृत्त्या अधिकरणे इत्यपि अनुवर्तते। एतत् सर्वं व्याख्यात्रापि अग्रे वक्ष्यते इति गतपाठे उक्तं। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थम् आसन्। निपुणो राज्ञ इति साधुशब्दप्रयोगे तु अर्चां विनापि सप्तमी भवत्येव। साधुप्रयोगे च इत्युक्तेः इह साधुग्रहणं तु अर्चायां प्रत्यादियोगे सप्तमी निवृत्त्यर्थम् अप्रत्यादिभिरिति प्रतिपरि अनु एतैर्योगे सति साधुनिपुणाभ्यां योगेऽपि न सप्तमीति भावः। प्रसितोत्सुकाभ्यां तत्परे प्रसितासक्ताविष्टार्थोद्युक्त उत्सुकः इत्यमरः वैषयिकाधिकरणत्वे सप्तम्यामेव प्राप्तायामिदं वचनं। नक्षत्रे च लुपि नक्षत्र इत्यनन्तरं प्रकृत्यर्थे सतीति शेषः इति एतावत्पर्यन्तः च भागः व्याख्यायाः अस्माभिः पठितः। अयम् अस्माकं क्रमे 38 पाठः अस्य प्रकरणस्य नाम कारकप्रकरणस्य अस्माकं क्रमे सम्पन्नः। अधुना तावत् कारकप्रकरणस्य अस्य अस्माकं क्रमे 39 पाठः आरब्धो भवति। तत्र अग्रे सूत्रम् अस्माभिः पठनीयं वर्तते। नाम नक्षत्रे च लुपि इति सूत्रस्थः शेषः अस्माभिः अग्रे अथवा सूत्रस्थः विशेषः अग्रे पठनीयः वर्तते।
कथयति व्याख्याता लुप् शब्देन लुप् संज्ञया लुप्तप्रत्ययार्थो विवक्षितः। एवं खलु लुप् संज्ञया लुप्तप्रत्ययार्थः विवक्षितः तद् उदाहरणे स्फुटीभविष्यति। तदाह नक्षत्रे प्रकृत्यर्थे इति। तत्र सूत्रार्थः द्रष्टव्यः मूले नक्षत्रे प्रकृत्यर्थे यः लुप् संज्ञया लुप्यमानस्य प्रत्ययस्य अर्थः तत्र वर्तमानात् तृतीया सप्तम्यौ स्तः अधिकरणे इति। अत्र किञ्चित् तद्धितविषयस्यापि प्रवेशः भविष्यति, स्पर्शः भविष्यति, यत्कारणात् वयम् अत्र उदाहरणं स्फुटतया अवगन्तुं शक्ष्यामः। यद्यपि तद्धितप्रकरणं तु अग्रे पठनीयं वर्तते, तथापि प्रकृते तत्र तन्नाम सामान्यतया यावान् स्पर्शः प्रकृते अपेक्षितस्य तद्धितभागस्य अपेक्षितः तावन्तं तु वयं करिष्यामः एव। आम्, कथयति व्याख्याता तदाह नक्षत्रे प्रकृत्यर्थे। आम्, सूत्रार्थः दृष्टः। अधिकरण इति कथयति। सप्तम्यधिकरणे च इत्यतः मण्डूकप्लुत्या तदनुवृत्तेरिति भावः इति पठितमेव। सम्यक्। अग्रे उच्यते मूलेनेति। आदौ अर्थः द्रष्टव्यः। मूले यः अर्थः उक्तः वर्तते सः द्रष्टव्यः। तत्र नक्षत्रे प्रकृत्यर्थे यः लुप्संज्ञया लुप्यमानस्य प्रत्ययस्य अर्थः, लुप्यमानस्य प्रत्ययस्य अर्थः नाम कया लुप्संज्ञया तत्र वर्तमानात् तृतीया सप्तम्यौ स्तः इति। अधिकरणे इति अधिकरणार्थे। सम्यक्। ततः मूलेन आवाहयेत् देवीं श्रवणेन विसर्जयेत् इति उदाह्रियते अग्रे। एवं खलु। नाम मूलनक्षत्रेण युक्तः यः कालः वर्तते तस्मिन् काले देव्याः आह्वानं कुर्यात्। अपि च श्रवणनक्षत्रकालः यः वर्तते तस्मिन् काले विसर्जनं कुर्यात् इति भावः। एवं खलु। इदानीम् अत्र भवन्तः काशिकायां यदि उदाहरणं पश्यन्ति तर्हि तत्र उदाहरणं प्रदत्तं मघाभिः पललौदनं, मघसु पललौदनम् इति उदाहृतं दृश्यते। पललशब्दस्यापि अनेकः अर्थः भवति, आमिषार्थोऽपि भवति। अस्तु, प्रकृते तु उदाहरणं दत्तं। मूले नाम कश्चन देव्याः भक्तः वर्तते, सः देव्याः पूजां करोति, तर्हि तस्याः देव्याः आह्वानं मूलनक्षत्रे कुर्यात्, श्रवणनक्षत्रे विसर्जनं कुर्यात्। पौराणिकानाम् अनुष्ठानेषु अयं प्रसङ्गः, विशिष्य तत्रापि शाक्तानां। मूले श्रवणे इति वा, पक्षे सप्तमी अपि भवति एव। तृतीया सप्तम्यौ इत्युक्तं खलु। गतसूत्रात् तृतीया अपि स्वीकृता वर्तते, सप्तमी अपि स्वीकृता वर्तते, ततः अपि गतसूत्रात्। पक्षे मूले आह्वयेत् देवीं, मूले आवाहयेत् देवीं श्रवणेन विसर्जयेत् इत्युच्यते। एवं खलु। आह्वयेत् आह्वानं भिन्नम्, आवाहनं भिन्नम्। अत्र आङ् उपसर्गपूर्वक वः प्रापणे, आङ् उपसर्गपूर्वकः वः प्रापणे इति धातुः भवति। सम्यक् इति। ततः लुपि किं पुष्ये शनिः
एवं नाम परन्तु अत्र आदौ कथं लुप् जातं वर्तते, लुपर्थः कः नाम यदुक्तं खलु लुप्यमानस्य प्रत्ययस्य अर्थः तत्र वर्तमानः तृतीयासप्तम्यां तत्तु ज्ञातव्यं वर्तते खलु। व्याख्याता कथयति मूलनक्षत्रयुक्तकालः इत्यर्थः। ततः कथयति नक्षत्रेण युक्तः कालः इत्यण। इदं सूत्रमस्ति ताद्धितं सूत्रं यच्च अस्माभिः अग्रे पठिष्यते। लुबविशेषे इति तस्य लुपु अधिकरणे किं नक्षत्रेण युक्तः कालः इत्येतस्मिन् अर्थे अणप्रत्ययः भवति, तद्धितेषु पठिष्यते। तदनन्तरं तदेव लुबविशेषे इति तस्य लुप् भवति। इदानीं सूत्रार्थं पश्यन्तु। मूलेन क्षन्तव्यं नक्षत्रे प्रकृत्यर्थे यः लुप् संज्ञया लुप्यमानस्य प्रत्ययस्य अर्थः नक्षत्रेण युक्तः कालः इत्येतस्मिन् अर्थे अणप्रत्ययः भवति, तस्य लोपः भवति, नाम लुपालोपः भवति, परन्तु तस्य अर्थः तु तत्रैव भवति, तत्रैव तिष्ठति वा न वा। अतः तत्र नाम तादृशे अर्थे वर्तमानात् नाम यः प्रकृतिभूतशब्दः वर्तते, यथा प्रकृते उदाहरणे मूल इति वर्तते, एवं खलु, श्रवण इति च वर्तते। आभ्याम् उभाभ्याम् अपि मूलेन युक्तः कालः इत्येतस्मिन् अर्थे, श्रवणेन युक्तः कालः इत्येतस्मिन् अर्थे मूल अपि च नक्षत्र इति क्षन्तव्यः। श्रवण इति शब्दात् तत्र अण् इति प्रत्ययः भवति, एवं खलु। परन्तु तस्य लुप् भवति एतद् लुपविशेषे इत्यनेन, तदपि सः तल्लुपविधानमपि अस्माभिः अग्रे पठिष्यते। परन्तु अर्थस्तु तत्र तिष्ठति। कः नक्षत्रेण युक्तः कालः इति अर्थस्तु तत्र भवत्येव प्रत्ययलक्षणत्वं समाश्रित्य। अर्थस्य उपस्थित्यर्थं प्रत्ययलक्षणत्वं तु भवत्येव, अङ्गकार्यं न भवति, सः विषयः भिन्नः, एवं खलु इत्यस्ति। अग्रे कथयति अधिकरणे किं मूलं प्रतीक्षते इति। अधिकरणे इत्युक्तं तत्र नाम मूलनक्षत्रं श्रवणनक्षत्रं च अधिकरणरूपं भवति, अतः तत्र सप्तमी विभक्तिः भवति इति भावः। मूलं प्रतीक्षते इत्यत्र तु अधिकरणत्वं नास्ति, अत्र तु मूलस्य कर्मत्वेन विवक्षा वर्तते इति भावः। नक्षत्र इति किं पञ्चालेषु तिष्ठति इत्यस्ति। कथयति इह जनपदे लुप् इत्यस्ति, इति लुप् तेन लुप् विधीयते। अपि च नक्षत्रवाचकः अपि अयं शब्दः नास्ति, पञ्चालशब्दः, अयं तु जनपदवाचकः वर्तते। जनपदे लुप् इत्यनेन तत्र लुप् भवति, लुप् जातः, परन्तु नक्षत्रवाचकः एषः शब्दः नास्ति इति कृत्वा प्रकृतसूत्रेण तृतीयासप्तम्यौ न भवतः इति। अतः अत्र सप्तमी एव भवति, पक्षे तृतीया न भवति इति भावः। पञ्चालेषु तिष्ठति इत्यत्र। ततः अग्रे आम्, मूले किमपि उच्यते वा? मूले श्रवणे वा इति लुपि किं पुष्ये शनिः इत्यस्ति इति प्रत्युदाहरणं प्रदत्तं वर्तते। पुष्ये शनिः इत्यत्र यः प्रत्ययः विहितः वर्तते तस्य लोपः न जातः वर्तते। एवं खलु। तत्र पुष्य इत्यत्र पुष् इति शब्दात् यति सति पुष्य इति शब्दः सिद्धः भवति, एवं खलु। प्रकृते कालशब्दार्थे अणप्रत्ययः न, नाम नक्षत्रेण युक्तः कालः इत्येतस्मिन् अर्थे तत्र अणप्रत्ययः न जातः वर्तते इत्यस्ति विशेषः। सम्यक्। अत्र तु
पुष्यसिद्ध्यौ नक्षत्रे इत्यनेन तत्र क्यप प्रत्ययः उच्यते। तत्सर्वं वयम् अग्रे पठिष्यामः। प्रकृते लुप् न जातः वर्तते, अतः प्रकृते तृतीया न भवति, परन्तु सप्तमी एव भवति, पुष्ये इति एवं रीत्या। ततः अग्रिमं सूत्रमधुना पठामः। अस्मिन् गतसूत्रे तु तावत् एतावानेव विशेषो भवति। अग्रे सूत्रं वर्तते सप्तमी पञ्चम्यौ। मूले पश्यामश्चेत् सप्तमी पञ्चम्यौ कारकमध्ये इत्यस्ति। सप्तमी च पञ्चमी च, सप्तमी पञ्चम्यौ कारकमध्ये इति द्वितीयं पदम् अपि सप्तमी विभक्तेः एकवचनान्तं वर्तते। तत्र कारकयोः मध्यं कारकमध्यं, तस्मिन् कारकमध्ये इति विग्रहः ज्ञातव्यः। सम्यक्। प्रकृतसूत्रं प्रति कालाध्वनोरत्यन्तसंयोगे इत्येतस्मात् सूत्रात् कालाध्वनोः इत्यनुवर्तते। ततः तत्र सूत्रार्थः कर्तव्यः। व्याख्याता कथयति कारकशब्दः कर्तृत्वादिशक्तिपरः। एवं खलु? तत्र नाम कारकशब्दः कर्ता, कर्म, करणम् इत्यादीनां कृते अस्माभिः व्यवहृतः दृष्टः। कारके इति अधिकारोऽपि कृतः। परन्तु अत्र विशेषेण यथा उदाहरणाय कर्तृकारकं वर्तते। कर्ता एकं कारकम् इति भिन्नः विषयः। कर्तृगतं कर्तृत्वाख्या शक्तिः, कर्तृगता कर्तृत्वाख्या काचित् शक्तिः, सः भिन्नः विषयः। अतः अत्र कथयति कारकशब्दः कर्तृत्वादिशक्तिपरः इत्युक्तम्। इदानीम् एषा या शक्तिः वर्तते, कीदृशी शक्तिः अत्र विवक्षिता वर्तते, तद् उदाहरणकथनसमये इतोपि स्फुटीभविष्यति। कथयति न तु कर्त्रादिपरः, स्पष्टं कुर्वन्नस्ति। कर्ता कर्म कारणं, कर्ता कर्म करणं सम्प्रदानम् इत्येवम् अत्र कारकं न विवक्षितं वर्तते। परन्तु प्रकृते तु कर्तृत्वादिशक्तिपरः कारकशब्दः वर्तते। कुतः? व्याख्यानात्। व्याख्यानबलात् इत्थम् अत्र उच्यते इति। सम्यक्। कथयति मध्यस्य अवधिद्वयसापेक्षत्वात् कारकयोः मध्यम् इति विग्रहः। नाम कारकमध्ये इत्येतस्य पदस्य कः अर्थः इति चेत् मध्यस्य अवधिद्वयसापेक्षत्वात्, नाम मध्यस्य मध्यस्थस्य कस्यचित् अस्माभिः निर्णयः कर्तव्यः। यदि आम्, अयं मध्यस्थः अथवा अयं मध्ये तिष्ठति अथवा अयं मध्यभागः, तर्हि तत्र अवधिद्वयं यद्भवति तस्य अपेक्षा भवति, अवधिद्वयस्य सापेक्षत्वं भवति वा न वा? अवधिद्वयं तत्र अपेक्षितमेव भवति। यथा भारतवर्षस्य मध्यभागः मध्यप्रदेशः इत्युच्यते अस्माभिः वर्तमाने, तर्हि प्रथमः अवधिः तत्र काश्मीरदेशः कश्चन निर्णेतव्यः, निश्चेतव्यः, ग्राह्यः वा। अन्तिमः अवधिः तत्र कन्याकुमारीदेशः अथवा तमिळ्देशः ग्राह्यः। एवं रीत्या तदाह शक्तिद्वयमध्ये इति। अतः सूत्रार्थः तत्र उच्यते। शक्तिद्वयमध्ये यौ कालाध्वानौ ताभ्याम् एते स्तः इति। एवं खलु?
शक्तिद्वयमध्ये यौ कालाध्वानौ, तत्र कालवाचकशब्दः वा अथवा अध्ववाचकशब्दः वा, अध्ववाचकशब्दः अस्माभिः तत्र तत्र असकृतपठितः। ताभ्याम् एते स्तः, नाम एते विभक्त्यौ। के विभक्त्यौ? ये विभक्त्यौ सूत्रे एव साक्षात् उक्तौ वर्तेते। ते के विभक्त्यौ इति चेत् ते सप्तमी पञ्चम्यौ स्तः खलु। अतः सप्तमी विभक्तिः पञ्चमी च विभक्तिः तत्र भवति इत्युच्यते। एवं किल। ततः अग्रे कथयति कालाध्वनोः इत्यनुवृत्तं पञ्चम्यन्ततया विपरिणम्यते इत्याह यौ कालाध्वानौ। ताभ्याम् इति सूत्रस्य अर्थः। इदानीं सामान्येन अर्थः पठितः, सूत्रस्य अपेक्षाः सामान्येन श्रुताः ज्ञाताः, परन्तु किं तत्र उदाहरणं, कथमुदाहरणे समन्वयनम् इति अग्रे उच्यते। तत्र कथयति अद्य भुक्त्वा यं द्व्यह्ने द्व्यहाद्वा भोक्ता इति इत्यस्ति। नाम अयम् अद्य भुक्त्वा, अद्य खादनं करोति, ततः दिनद्वये अथवा दिनद्वयानन्तरं खादिष्यति इति भावः। तत्र किं कथयति व्याख्याता इति द्रष्टव्यं। कथयति अद्य भुक्त्वा द्व्यहे अतीते तत्समीपे तृतीये हनि भोक्ता इत्यर्थः। तृतीये अह्नि एषः खादिष्यति इति भावः। सम्यक् कथयति भविष्यति लुट्, नाम भविष्यतर्थे लुट् प्रत्ययः अत्र वर्तते। लुट् लकारोऽपि, परन्तु सः वस्तुतः प्रत्ययः, तद् तिङन्तेषु इतोपि स्पष्टं भविष्यति। सम्यक् कथयति कर्तृशक्त्योः इति मूले अवलोकनीयं। कर्तृशक्त्योः मध्ये अयं कालः इति, वा न वा? कर्तृशक्त्योः मध्ये अयं कश्चन कालविशेषः वर्तते। अद्य भुक्त्वा अयं द्व्यह्ने द्व्यहाद्वा भोक्ता। कथयति कथं कर्तृशक्तिद्वयं भवति तत् प्रतिपादयति व्याख्याता। अद्यतनभुजिक्रियानिरूपितकर्तृत्वस्य द्व्यहोत्तरदिनगतभुजिक्रियानिरूपितकर्तृत्वस्य च इत्यर्थः इत्युच्यते। एवं खलु। अद्यतनभुजिक्रिया, भोजनक्रिया या वर्तते, तन्निरूपितकर्तृत्वं तस्य द्वयोत्तर, नाम दिनद्वयानन्तरं भुजिक्रिया नाम भोजनक्रिया, भक्षणक्रिया, तन्निरूपितकर्तृत्वं तस्य च इत्यर्थः भवति। कर्तृशक्त्योः मध्ये, एतादृश कर्तृशक्त्योः मध्ये मध्यस्थः अयं कालः वर्तते इति भावः। अतः तत्र सप्तमी पञ्चमी च द्व्यहे द्व्यहाद्वा भोक्ता। कथयति कारकशब्दस्य कर्त्रादिपरत्वे तु इह न स्यात्। कुतः? क्ताप्रत्ययस्य कर्त्रेकत्वे विधानात् इति। कारकशब्दस्य यदि इत्थम् उच्येत, नाम कारकशब्देन तत्र कर्त्राद्यर्थ एव गृह्येत, तर्हि क्त्वाप्रत्ययस्य कर्त्रेकत्वे विधानं, नाम समानकर्तृकयोः पूर्वकाले इति सूत्रमग्रे पठनीयम्। एवं खलु। नाम समानः एव कर्ता तत्र क्रियाद्वयस्य स्यात्। एवं खलु। तर्हि प्रकृते समानकर्तृकत्वात् मध्यस्थत्वं न लभ्येत। अतः कर्तृगतशक्तिः अत्र विवक्षिता वर्तते इति भावः। सम्यक् अग्रे कथयति कर्तृशक्तिस्तु भुजिक्रियाभेदात् भिद्यते एव।
भुजिक्रियाभेदात् अद्यतनभुजिक्रिया भिन्ना, दिनद्वयानन्तरं या प्रवर्त्स्यति भुजिक्रिया सा भिन्ना, एवं खलु। अतः भुजिक्रियाभेदात् कर्तृशक्तिस्तु भिद्यते, परन्तु कर्ता न भिद्यते। अयं यः कर्ता अद्यापि स एव अस्ति, पश्चादपि स एव अस्ति, मानव। अतः प्रकृते कर्तृत्व तद् नाम सूत्रार्थकरणवेलायां शक्तिद्वयमध्ये इत्युक्तं, कर्तृत्वादिशक्तिद्वयमध्ये इत्युक्तम् इति भावः। सम्यक्। इति तु तत्र नाम कर्तृत्वादिशक्तिद्वयमध्ये उदाहृतम्। व्याख्याता कथयति कारकद्वयमध्येऽप्युदाहरति इति। इदानीं प्रकृते कर्तृत्वादिशब्दः अपि स्वीक्रियते, परन्तु कारकार्थः नाम साक्षात् कर्ता कर्म इत्येवं रीत्या कारकार्थोऽपि स्वीक्रियते। अतः तादृशकारकद्वयमध्ये कालवाचकात् वा अध्ववाचकात् वा उदाहरणमपि सम्भवति। सम्यक्। कथयति इहस्थोऽयं, तत्र मूले उच्यते, उदाहरणं द्रष्टव्यम्। इहस्थः अयं क्रोशे क्रोशाद् वा लक्ष्यं विध्येत् इति। एवं खलु। कथयति इहापि देशतः सामीपिकम् अधिकरणत्वं पञ्चमी सप्तम्योः अर्थः। वाक्यद्वयं सम्पद्यते। किम्? इहस्थः अयं क्रोशे लक्ष्यं विध्येत् इत्येकम्, इहस्थः अयं क्रोशात् लक्ष्यं विध्येत् इति च वाक्यान्तरं भवति। सम्यक् इत्यस्ति। कथयति इह तिष्ठन् अयम् इश्वासः, इश्वासो नाम धनुः, धनुषः नामान्तरं भवति। एवञ्च तत्र महान् महत् इश्वासः यस्य सः महेश्वासः इति खलु उच्यते। अर्जुनस्य कृते अपि वदति श्रीकृष्णः असकृत् महाभारते। कथयति इह तिष्ठन् अयम् इश्वासः इषुण, इषुः नाम बाणः, कोशोत्तरसमीपदेशे लक्ष्यं विध्येत् इत्यर्थः। कथयति कर्तृकर्मशक्त्योः मध्ये अयं देशः इति। वा न वा? परन्तु कर्तृकर्म नाम पूर्वं यद् उक्तं खलु, व्याख्यात्रा यद् वचनम् आरब्धं तत्र किञ्चित् स्पष्टीकरणं कर्तुम् इच्छामि। कारकद्वयमध्ये अपि उदाहरति इति उक्तं खलु। नाम कारकद्वये या शक्तिः वर्तते तच्छक्तिद्वये उदाहरति। नाम अत्र इदानीं भिन्नं कारकं भिन्नं भिन्नं वर्तते, भिन्नस्य भिन्नस्य कारकस्य भिन्ना भिन्ना शक्तिः अत्र विवक्षिता वर्तते। प्राक्तन उदाहरणे तु कारकमेकमेव आसीत्, कर्तृकारकमेव। अद्य भुक्त्वा अयं द्व्यहाद्वा भोक्ता, परन्तु तत्र कर्तृत्वादिशक्तिभेदः आसीत्। अधुना तथा नास्ति। अधुना कारकद्वयं, कारकमपि भिन्नं वर्तते। कर्तृकारकमेकं वर्तते, कर्मकारकमपरं वर्तते। तयोः अत्र तद्गतशक्त्योः विषये शक्त्योः मध्यस्थविषयः अत्र विवक्षितः वर्तते इति भावः। सम्यक्। अग्रे कथयति कर्तृकर्मशक्त्योरिति। मूले उक्तं खलु कर्तृकर्मशक्त्योर्मध्ये अयं देशः, अपि च अध्ववाचकात् सप्तमी पञ्चम्योः इदम् उदाहरणं। कारकं भिन्नं भिन्नं भवति, अपि च कारकगतशक्तिः अपि भिन्ना भिन्ना एव अस्ति। सम्यक्। नाम पूर्वावधिकः उत्तरावधिकः वा उत्तरावधिकं वा कारकं तत्र समानं भवितुम् अर्हति, परन्तु तद्गतशक्तिभेदः तु भवति।
कारकभेदः अपि भवितुमर्हति। कारकभेदः अस्ति यदि शक्तिभेदोऽपि भविष्यत्येव। समानः एव, नाम एकमेव कारकमपेक्षितं शक्तिद्वयस्य गणनाय यथा प्रथमे उदाहरणे अस्ति तथा न भवति इति भावः। एवं खलु कथयति। कारकशब्दस्य कर्तृत्वादि अग्रे भिन्नः विषयः। तर्हि पश्यन्तु, इदं यद् उदाहरणम् अधुना अस्माभिः दृष्टम्, इहस्थः अयं क्रोशे क्रोशाद्वा लक्ष्मीं विध्येत्, तर्हि तत्र कर्तृकारकं किं वर्तते? अयम्, एषः कश्चन। पूर्वावधिकम्। उत्तरावधिकं किं वर्तते? कर्मकारकं। किं तद्? लक्ष्यम् इति। तत्कारकद्वयशक्त्योः मध्ये यद् अध्ववाचकः शब्दः, तस्मात् सप्तमी अपि भवति पञ्चमी अपि भवति। अतः इहस्थोऽयं क्रोशे क्रोशाद्वा लक्ष्मीं विध्येत् इति। नाम इतः अत्र स्थितः एषः एकक्रोशानन्तरमपि लक्ष्यभेदनं करोति, कुर्यात् इति भावः। एवं खलु इत्यर्थः उच्यते। सम्यक्। ततः अग्रे कथयति, कारकशब्दस्य कर्त्रादिपरत्वे तु इहैव स्यात्। नाम यदि कारकशक्त्यर्थः कर्तृत्वादिशक्त्यर्थः यदि न स्वीक्रियेत, तत्र साक्षात् कर्त्रादिपरत्वमेव, कर्त्रादिपरत्वार्थेव यदि स्वीक्रियेत, तर्हि तु इहैव स्यात्। नाम इहैव, अत्रैव विभक्तिविकल्पः स्यात्, अन्यत्र न स्यात्। क्व? अद्य भुक्त्वा अयम् इत्यत्र न स्यात्। इहैव स्यात् नाम अस्मिन् उदाहरणे एव स्यात्। अस्मिन् उदाहरणे नाम इहस्थोऽयं क्रोशे क्रोशाद्वा लक्ष्यं विध्येत्। यतोहि अत्र भिन्नं कारकद्वयं वर्तते। अद्य भुक्त्वा अयं द्व्यहे द्व्यहाद् वा भोक्ता इत्यत्र न स्यात् इति भावः। इति सूचयितुम् इदमप्युदाहृतं। विशेषेण इदम् उदाहरणमपि प्रदत्तम् अस्य उदाहरणस्य दाने अथवा अत्र उपस्थापने प्रयोजनं किञ्चन भवति इति भावः। सम्यक्। इदानीम् अग्रे कश्चन विशेषः व्याख्यात्र उच्यमानः अस्ति। ननु लोके लोकाद् वा अधिकः हरिः एवं खलु इत्यत्र अवधित्वसम्बन्धे शेषषष्ठ्येव उचिता इत्याशङ्क्याः इति। लोके लोकाद् वा अधिकः, समीचीनं। कः? हरिः। अत्र अवधित्वसम्बन्धे नाम सम्बन्धः खलु, अतः शेषषष्ठी एव भवेत् खलु। अतः लोकस्य अधिकः हरिः इत्येवं स्यात् खलु इति आशङ्क्याः। अधिकशब्देन इति मूले अवलोक्यताम्। अधिकशब्देन योगे सप्तमी पञ्चम्यौ इष्यते। नाम सप्तमी पञ्चम्योः प्रसङ्गः प्रचलति खलु प्रकृतसूत्रे, सप्तमी पञ्चम्यौ कारकमध्ये। तर्हि अन्योपि कश्चन विशिष्टः शब्दः अस्ति यद्योगे सप्तमी पञ्चमी विभक्त्यौ भवतः। सप्तमी पञ्चम्यौ अथवा पञ्चमी सप्तम्यौ विभक्ती भवतः। सम्यक्। परन्तु तत्र नाम तदर्थं तत्पदं वर्तते अथवा सः शब्दः वर्तते अधिक इति। तद्योगे सप्तम्याः विधानाय अथवा पञ्चम्याः विधानाय सूत्रं किमपि नास्ति, पृथक्तया सूत्रं नोक्तं वर्तते। सम्यक्। अतः तत्र उच्यते, उपायः उच्यते अधिकशब्देन इति। मूलोक्तं खलु अधिकशब्देन योगे सप्तमी पञ्चम्यौ इष्यते। कुतः इष्यते? किमपि सूत्रं प्रमाणं विनिगमकं वा स्यात् खलु इति चेत् तत्र उच्यते लोके लोकाद्वेति इति। कथयति? लोके लोकाद्वा अधिको हरिः इति।
नैव, परन्तु सत्यं ततः पूर्वं विनिगमकं दत्तं खलु, किं तदस्मिन् अधिकमिति दशान्ता डः अग्रे पठिष्यते इति। यस्मादधिकं यस्य चेश्वरवचनम् इति च सूत्रनिर्देशात् इत्यस्ति। एतत् सूत्रनिर्देशादपि इदं भवति इति। सम्यक्। अतः प्रकृते स्वयं सूत्रकारेण अधिकशब्दयोगे सप्तम्याः पञ्चम्याश्च प्रयोगः कृतः अस्ति भोः। अतः प्रकृते क्लेशः एव नास्ति। विशेषेण सूत्रं किमपि न स्यात्, परन्तु सूत्रकारव्यवहारद्वारा इत्थम् अस्माभिः अत्र अवलोक्यते यत् अधिकशब्दयोगे सप्तमी अपि भवति पञ्चमी अपि भवति, यतोहि तत् अस्मिन् अधिकं। पश्यन्तु, अधिकशब्दयोगे अस्मिन् इति सप्तमी प्रयुक्ता सूत्रेण। यस्मात् अधिकम्, अत्र पश्यन्तु, अधिकशब्दयोगे पञ्चमी अपि प्रयुक्ता अस्ति स्वयं सूत्रकारेण। अतः प्रकृते तत्र अधिकशब्दयोगे एतद्विभक्तिद्वयम् अवगन्तव्यं। व्याख्याता कथयति लोके लोकाद्वेति अवधित्वसम्बन्धः सप्तमी पञ्चम्योः अर्थः लोकापेक्षया श्रेष्ठ इत्यर्थः इत्युच्यते। एवं खलु। अग्रे अधेः कर्मप्रवचनीयकार्यं वक्ष्यन् कर्मप्रवचनीयसंज्ञामाः इति। नाम अधि इत्येतस्य कर्मप्रवचनीयकार्यं वक्ष्यन्, कर्मप्रवचनीयकार्यम् अग्रे उच्यते। सप्तमी विभक्तिः, सप्तमी विभक्तिविधानं कर्मप्रवचनीयसंज्ञां कथयति। किं कथयति? सूत्रम् अस्ति। तत्र सूत्रं वर्तते अधिरीश्वरे इति। तत्र अधिः इति एकं पदं वर्तते, अपरञ्च ईश्वरे इति पदं वर्तते। सम्यक्। अधिः इति प्रथमान्तं वर्तते, ईश्वरे इति च सप्तम्यन्तं वर्तते। अपि च भवन्तः जानन्ति, इतः पूर्वं निपाताः अपि पठिताः भवन्ति। प्राग्रीश्वरान् निपाताः, ततः आरभ्य अधिरीश्वरे इत्यस्य शब्दः यस्मिन् सूत्रे पठितः वर्तते तावत् पर्यन्तः भागः अष्टाध्याय्याः विवक्षितः वर्तते इति भावः। सम्यक्। ततः व्याख्याता कथयति ईश्वरशब्देन ईश्वरत्वं स्वस्वामिभावसम्बन्धात्मकं विवक्षितम्। अपि च प्राथमिकम् इदं सूत्रं, नाम प्रथमाध्यायस्थम् इदं सूत्रं वर्तते। सम्यक्। अतः प्रकृते किं किम् अनुवर्तते तदपि द्रष्टव्यं। कर्मप्रवचनीयाः इति अधिकारे इदं भवति। तदेव कथयति व्याख्याता कर्मप्रवचनीयाः इत्यधिकृतम् एकवचनान्ततया विपरिणम्यते इति। एवं किल तदाह स्वस्वामीति सूत्रार्थः द्रष्टव्यः। स्वस्वामिसम्बन्धे अधिः कर्मप्रवचनीयसंज्ञः स्यात्। स्वस्वामिसम्बन्धे, एवं खलु। तत्र कर्मप्रवचनीययुक्ते इत्यनुवर्तते, तदाह कर्मप्रवचनीये इति मूले उक्तं खलु। स्वस्वामिसम्बन्धे अधिः कर्मप्रवचनीयसंज्ञः स्यात्। उदाहरणे इतोपि स्फुटीभविष्यति विषयः। सम्यक् इत्यस्ति। ततः अग्रे सूत्रम् अत्र पठनीयं वर्तते, नाम कस्य सूत्रस्य अत्र विधानं भवति इति। अग्रिमसूत्रं प्रति इङ्गितं करोति व्याख्याता यस्मादधिकं मूले द्रष्टव्यं। यस्मादधिकं यस्य चेश्वरवचनं तत्र सप्तमी इत्यस्ति। यस्मादधिकम् इति अधुनैव ज्ञापकमपि पठितं खलु पूर्वं, नाम
अधिकयोगे पञ्चमी अपि भवति। अतः तत् सूत्रम् अधुना अस्माभिः पठ्यमानं वर्तते, पूर्वं न पठितं वर्तते। अपि च तदस्मिन् अधिकमिति दशान्ताड्डः इत्यपि सूत्रम् अग्रे पठिष्यते। सम्यक्। आम्, कर्मप्रवचनीययुक्ते इत्यनुवर्तते द्वैतीकम् इदं सूत्रम्, अर्थात् द्वितीयाध्यायस्थं। सम्यक्। तर्हि कर्मप्रवचनीययुक्ते द्वितीया इति पूर्वं पठितं खलु, ततः एव कर्मप्रवचनीययुक्ते इत्यनुवर्तते। सम्यक्। कथयति अत्र कर्मप्रवचनीयेति सूत्रार्थः मूले द्रष्टव्यः। अत्र कर्मप्रवचनीययुक्ते सप्तमी एवं खलु, यस्मादधिकं यस्य चेश्वरवचनं तत्र सप्तमी इत्युच्यते। एवं खलु। अतः एतद् उदाहरणे स्फुटीभविष्यति। इतोपि किमुच्यते, उपपरार्ध इति। उपपरार्धे हरेर्गुणाः इत्युच्यते। उपपरार्धे अत्र उप इत्येतस्य कर्मप्रवचनीयसंज्ञा अस्माभिः पूर्वं पठिता वर्तते, उपोधिके च। तत्र इदमपि उक्तमासीत्, सप्तमी विधानमत्र अग्रे वक्ष्यते इति। एवं खलु। अतः अवधित्वं सप्तम्यर्थः इति खलु उच्यते। उदाहरणे कथयति, तदाह परार्धादधिकाः इत्यर्थः। मूले अवलोक्यते परार्धादधिकाः इत्यर्थः, नाम हरेः परार्धादधि, नाम परार्ध इति संख्याविशेषः, ततोपि अधिकाः हरेः गुणाः वर्तन्ते इति भावः। अग्रे कथयति, यस्मादधिकं संख्यान्तरं न विद्यते तत्परार्धं। पश्यन्तु, परार्धशब्दविषये अपि कथयति। संख्यान्तरमेव न विद्यते, तत्परार्धं भवति, तदपेक्षया इत्यर्थः। उदाहरणस्य अर्थः बोधितः। ततः कथयति, नाम उदाहरणस्य अर्थः अत्र उक्तः। ततः कथयति, उपोधिके च इति उप इत्यस्य कर्मप्रवचनीयत्वस्य इदं फलम्। एवं खलु। नाम कर्मप्रवचनीयसंज्ञा उपोधिके च इत्यनेन वर्तते। कस्य? उप इत्येतस्य। यत् अधिकार्थे अत्र प्रयुक्तं वर्तते इदम्। अतः तत्र कर्मप्रवचनीयसंज्ञा विहिता, तस्याः विहितायाः संज्ञायाः इदं फलं किं? सप्तमी विधानं। सप्तमी विधानम् अत्र उप एतद्योगे वक्ष्यते इति उपोधिके च इति सूत्रपठनवेलायां कदा? यदा द्वितीयाविभक्तिविषये अस्माभिः पठितमासीत्, तत्र उक्तमासीत् इति भवन्तः स्मरेयुः। सम्यक्। ततः कथयति, यस्येश्वरवचनम् इत्यस्य यत्सम्बन्धी ईश्वरः उच्यते ततः सप्तमी इत्येकः अर्थः। सम्यक्। अधि इति एतदादाय तु उदाहरणमग्रे वक्ष्यते। यतोहि अधि इत्येतस्य ईश्वरे इत्येतस्मिन् विषये अस्माभिः सप्तमी विभक्तिः पठिता, तस्य तु चर्चा अधुना आरब्धा। किमुक्तं पुनः पश्यन्तु। यस्य चेश्वरवचनम् इत्यस्य यत्सम्बन्धी ईश्वरः उच्यते ततः सप्तमी विभक्तिः भवति इति एकः अर्थः। इह यच्छब्दः कथयति, इह यच्छब्देन स्वम् उच्यते, एवञ्च स्ववाचकात् सप्तमी इति लभ्यते। एवं खलु। अग्रे कथयति, ईश्वरशब्दः भावप्रधानः प्रकृते वर्तते। यस्य ईश्वरत्वम् उच्यते ततः सप्तमी इति अन्यः अर्थः इति कश्चन अन्योपि अर्थः अत्र सम्भवति। यन्निष्ठम् ईश्वरत्वम् उच्यते ततः सप्तमी इति यावत्, नाम अयम् अर्थः अत्र लब्धो भवति। सम्यक्। एवञ्च
स्वामिवाचकात् सप्तमी इति लभ्यते इत्युच्यते। स्वामिवाचकात् शब्दात् सप्तमी विभक्तिः भवति इति लभ्यते। कथयति तदा ऐश्वर्ये तु स्वस्वामिभ्यां पर्यायेण सप्तमी इति। मूले पश्यन्तु, ऐश्वर्ये तु स्वस्वामिभ्यां पर्यायेण सप्तमी भवति इति। अधिभुवि राम इति कथयति। अधिः ईश्वरपर्यायः, सम्यक्, अधिरीश्वरे इत्यनेन उच्यते खलु। सम्बन्धः सप्तम्यर्थः, भुवः स्वामी रामः इत्यर्थः। नाम उदाहरणस्य अर्थः कः भवति? भुवः स्वामी, अत्र स्ववाचकात् सप्तमी विभक्तिः भवति। वा न वा? कस्मिन् उदाहरणे इदमुच्यते? अधिभुवि रामः, स्ववाच, तर्हि स्वं किं वर्तते? भूः, ततः सप्तमी विभक्तिः भवति। अग्रे उच्यते अधिरामे भूः, अत्र अधिः स्वशब्दपर्यायः, पूर्वम् अधिशब्दः ईश्वरपर्यायः। एतादृश अर्थद्वयमपि अधिरीश्वर इत्यतः लभ्यते। स्वस्वामिसम्बन्धे अधिकर्मप्रवचनीयसंज्ञा स्यात् इति खलु उक्तम्। तत्र अयं विशेषः उच्यते यत् स्ववाचकात् स्वामिवाचकात् च उभयस्मादपि सप्तमी विभक्तिः भवति इति भावः खलु। अतः अधिशब्दः यदा स्वशब्दपर्यायः वर्तते तदापि तत्र सप्तमी विभक्तिः भवति तद्योगे। अधिरामे भूः, अत्र रामः ईश्वरवाचकः वर्तते। सम्यक्, कथयति अत्र अधिः स्वशब्दपर्यायः, सम्बन्धः सप्तम्यर्थः, रामस्य स्वभूता भूः इत्यर्थः। नाम रामस्य स्वकीया एषा भूः वर्तते इति अत्र अर्थः भवति इत्युच्यते। अत्र स्वामिवाचकात् सप्तमी इति। स्वामिवाचकः कः? राम इति वर्तते, ततः सप्तमी। पूर्वं तु स्ववाचकात् शब्दात् सप्तमी विभक्तिः, स्ववाचकः कः? भूः वर्तते, ततः सप्तमी विभक्तिः भवति। परन्तु अधि इत्येतस्य आधिक्यस्य नैव, अधि इत्येतस्य ईश्वरार्थे विद्यमानस्य तु तत्र योगः अपेक्षितः वर्तते एव। नाम एतस्य कर्मप्रवचनीयत्वं यस्मिन् अर्थे उक्तं वर्तते तस्य तु अत्र अपेक्षा अस्ति एव, तस्य तु उपस्थितिः अत्र भवत्येव, भवेदेव इति भावः। सम्यक्, मानव अधिभुवि रामः इति प्रथमम् उदाहरणं। श्रीरामः पृथिव्याः स्वामी वर्तते इति भावः। अधिरामे भूः, अर्थात् पृथ्वी श्रीरामस्य अधीने वर्तते अथवा अधिकारविशेषे वर्तते, ईश्वरत्वे वर्तते इति भावः। समीचीनम् इति कश्चन विशेषः अत्र उक्तः। अग्रे कथयति समासपक्षे त्विति। पूर्वमुक्तं किं? सप्तमी शौण्डैः इति समासपक्षे तु रामाधीना इत्यस्ति। नाम कुतः? तत्र कथयति अग्रे अषडक्ष इत्यादिना खः सूत्रमस्ति एकम्। अषडक्षाशितङ्कुलङ्कर्मालं पुरुषाद्युत्तरपदात् खः, पञ्चमाध्यायस्य चतुर्थपादस्य सप्तमम् इदं सूत्रं भवति, अग्रे अस्माभिः पठिष्यते। रामस्य स्वभूत कथयति रामपक्षे त्विति समासचर्चा। समासपक्षे त्विति कथयति शौण्डादिगणे अधिशब्दस्य पठितत्वेन तेन अधिशब्देन रामे इति सप्तम्यन्तस्य समासे रामे अधि राम अधि सुब्लुक् इत्यादिकं कृत्वा समासे सति सो धातु प्रातिपदिकं सुब्लुकि रामाधिशब्दात्, नाम रामे इति सप्तम्यन्तेन इति सप्तम्यन्तस्य अधि इत्यनेन समासः यदि क्रियते तर्हि रामाधि इति खलु लब्धं भवति। कथयति रामाधिशब्दात् अषडक्षाशङ्कुलं कर्मालं पुरुषाद्युत्तरपदात् खः इति खप्रत्यये का स्थितिः जाता? रामाधि ख। ततः कथयति आयने ईनि यः फडखजघां प्रत्ययादीनाम् इति तस्य ईनादेशे
रामाधीना भूः इति सिद्ध्यति। रामाधीना भूः इति उदाहरणं चात्र सिद्ध्यति इति भावः। कोऽर्थः? रामस्वामिका इत्यर्थः। समीचीनम् इति कथयति। विभक्त्यर्थे अव्ययीभावे तु अधिरामं भूः इत्युच्यते। तदा अधिरामम् इति भविष्यति। यदि विभक्त्यर्थे अव्ययीभावः अत्र स्वीक्रियते तर्हि सम्यक् कथयति। रामाधिकरणिका भूः इत्यर्थः। कप्रत्ययस्य तु न अध्युत्तरपदत्वाभावात्। अध्युत्तरपदत्वमेव अपेक्षितं, ततः एव सप्तमी विभक्तिः भवति नान्यथा इति भावः। सम्यक् इति एतावान् विशेषः एतत् सूत्रगतः कश्चन अत्र भवति। सम्यक् अग्रे अत्र सूत्रं वर्तते विभाषा कृञ्। विभाषा इति प्रथमान्तं भवति, कृञ् इति सप्तम्यन्तं भवति। सूत्रमिदम् अपि प्राथमिकमेव, नाम प्रथमाध्यायस्य चतुर्थपादे इदं सूत्रं भवति। तत्र आम् अधिरीश्वरे इति सूत्रम् अनुवर्तते। कर्मप्रवचनीयाः इति च अधिकारः अत्र लभ्यते। सम्यक् तत्र किं कथयति व्याख्याता तद् द्रष्टव्यम्। अधिरीश्वर इत्यनुवर्तते कर्मप्रवचनीयाद्यतिकृतम् अस्तु। तदाह अधिः करोतौ इति मूले अवलोक्यताम्। अधिः करोतौ प्राक् संज्ञो वा स्यात् ईश्वरे अर्थे इति। कोऽर्थः? इतोपि सरलतया यदि कथयामः, कथयति व्याख्याता क्रियधातौ परे, नाम क्रियधातुः परतः अपेक्षितः। अधिः कर्मप्रवचनीयो वा स्यात्। अधिः इत्येतस्य कर्मप्रवचनीयसंज्ञा भवति, विकल्पेन भवति ईश्वरत्वे इति यावत्। ईश्वरत्वार्थे गम्यमाने, न ईश्वरत्वे गम्यमाने इति भावः। ईश्वरार्थे यदि गम्यमानः ईश्वरार्थः यदि गम्यमानः भवति तर्हि क्रियधातोः पूर्वं यदि अधि इति प्रयुक्तं भवति, एवं खलु। अपि च तदा स्वस्वामिभावसम्बन्धप्रतीतिः यदि जायमाना भवति तदा अधि इत्येतस्य विकल्पेन कर्मप्रवचनीयसंज्ञा भवति इति भावः। सम्यक् कर्मप्रवचनीयसंज्ञा अत्र उक्ता। इदानीम् एतद्योगे विभक्तिविधानमपि अत्र कर्तव्यं वर्तते। कथयति व्याख्याता तदाह अधिः करोताविधि सूत्रार्थः दृष्टः। अग्रिमापङ्क्तिः अपि पठिता। क्रियधातुः परे अधिः कर्मप्रवचनीयो वा स्यात् ईश्वरत्वे इति यावत् अग्रे कथयति यदत्र माम् अधिकरिष्यति। मूले पश्यन्तु, यदत्र माम् अधिकरिष्यति इत्यस्ति। तत्र अधि इति अस्ति। अधिकरिष्यति इति वयं क्रियापदं यदि पश्यामः तर्हि अधि इति करिष्यति इत्यतः पूर्वं प्रयुक्तं वर्तते। समीचीनम्। अतः तत्र अधि इत्येतस्य कर्मप्रवचनीयसंज्ञा भवति वा न वा? विभाषा कृञ् अधिकरोतु प्राक् संज्ञो वा स्यात्, नाम कर्मप्रवचनीयसंज्ञकः विकल्पेन भवति इति भावः। ईश्वरे अर्थे ईश्वरार्थे गम्यमाने इति भावः। एवमस्ति। तर्हि एकस्मिन् पक्षे एव कर्मप्रवचनीयसंज्ञा भवति, अपरस्मिन् पक्षे तु कर्मप्रवचनीयसंज्ञा न भवति। यस्मिन् पक्षे कर्मप्रवचनीयसंज्ञा न भवति तस्मिन् पक्षे तु अस्य गतित्वं वा उपसर्गत्वं वा तथैव रक्षितं भवति इति भावः। सम्यक् एतद् उदाहरणं पुरस्कृत्य वयम् अग्रिमे पाठे अग्रे इतोपि चर्चां करिष्यामः। अग्रिमः पाठः मन्ये अहम् अन्तिमः पाठः भविष्यति, लघुश्च पाठः। अत्र किञ्चित् इतोपि उदाहरणगताः व्याख्यागताश्च विशेषाः अग्रे अस्माभिः श्रोष्यन्ते।
अधुना तावत् एतं पाठमत्रैव उपसंहरामः। मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च कारकप्रकरणस्यास्य अस्माकं क्रमे एषः 29 पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।